अर्थमनर्थं भावय नित्यम् अर्थमनर्थं भावय नित्यम् नास्ति ततः सुखलेशः सत्यम् नास्ति ततः सुखलेशः सत्यम् पुत्रादपि धनभाजां भीतिः पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः सर्वत्रैषा विहिता रीतिः अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेशः सत्यम् अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेशः सत्यम् पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः अर्थमनर्थं भावय नित्यं नास्ति ततः सुखलेशः सत्यम् पुत्रादपि धनभाजां भीतिः सर्वत्रैषा विहिता रीतिः प्राणायामं प्रत्याहारम् प्राणायामं प्रत्याहारम् नित्यानित्यविवेकविचारम् नित्यानित्यविवेकविचारम् जाप्य समेत समाधि विधानम् जाप्य समेत समाधि विधानम् कुर्ववधानम् महदवधानम् कुर्ववधानम् महदवधानम् प्राणायामं प्रत्याहारम् नित्यानित्यविवेकविचारम् प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्य समेत समाधिविधानं कुर्ववधानं महदवधानं जाप्य समेत समाधिविधानं कुर्ववधानं महदवधानं प्राणायामं प्रत्याहारं नित्यानित्यविवेकविचारं जाप्य समेत समाधिविधानं कुर्ववधानं महदवधानं गुरुचरणाम्बुजनिर्भरभक्तः गुरुचरणाम्बुजनिर्भरभक्तः संसारादचिराद्भवमुक्तः संसारादचिराद्भवमुक्तः सेन्द्रियमानसनियमादेव सेन्द्रियमानसनियमादेव द्रक्ष्यसि निजहृदयस्थं देवं द्रक्ष्यसि निजहृदयस्थं देवं गुरुचरणाम्बुजनिर्भरभक्तः संसारादचिराद्भवमुक्तः गुरुचरणाम्बुजनिर्भरभक्तः संसारादचिराद्भवमुक्तः सेन्द्रियमानसनियमादेव द्रक्ष्यसि निजहृदयस्थं देवं सेन्द्रियमानसनियमादेव द्रक्ष्यसि निजहृदयस्थं देवं गुरुचरणाम्बुजनिर्भरभक्तः संसारादचिराद्भवमुक्तः सेन्द्रियमानसनियमादेव द्रक्ष्यसि निजहृदयस्थं देवम् इति श्रीशङ्कराचार्य विरचितः मोहमुद्गरः सम्पूर्णः इति श्रीशङ्कराचार्य विरचितः मोहमुद्गरः सम्पूर्णः